श्रीपरमात्मने नमः। अथ पञ्चदशोऽध्यायः। श्रीभगवानुवाच ऊर्ध्वमूलमदशाखम् अश्वस्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेद्वित् अधश्लोधव प्रसुतास्य शाखा गुणा प्रबुद्ध विषयपवाद अधसमूलान्यनुसन्ततानि कर्मानुबन्धीनि मनुष्यलोके न रूपमस्येततोपल्पयते नान्तो न चाल्दीञ्च समप्रतिष्ठा अस्वस्थमेन सुविरुद्धमूल मसङ्गशस्त्रेण ग्लुलेन छित्त्वा ततपदं तत्परिमार्जितव्यं यस्मिन् तान् निवर्तन्ति भूय त्वमेव चाद्यं पुरुषं प्रपद्ये यत प्रवृत्ति प्रसुता पुराणी निर्माणमोहाजितसङ्गदोषा आद्यायमित्यावलिनिवृत्तकामा द्वन्द्वैर्विमुक्ता सुखदुःखसंज्ञे गच्छन्त्यमूलापदमयं तत् न तदाश्रयते सूर्यो न शशाङ्को न पावकः यद्वत्ता न निर्वन्ते तदामः फलमं मम ममैवासो जीवलोके जीवभूतः सनातनः मम स्वस्थानि इन्द्रियाणि प्रकृतिस्थानि कल्सति सलिलं यदवमोति यचाप्युग्रामतीश्वर गृहीत्वैतानि संयान्ति वायुर्गन्धादिवासयात् श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चाय विषयानुपसेवते उत्क्रामन्तं स्थिरं वापि भुजनं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषा यतन्तो योगिनश्चैनं पश्यन्त आत्मनश्चितं यतन्तोऽप्यप्लुतात्मानो नैनं पश्यन्त चेतसि यदादित्यं कथं तेजो जगद्राजयते खलं यच्चन्द्रमसि यच्चाग्नो तत्तेजो विधिमामकं गामाविश्वच भूतानि धारयाम्यहमोजसा पुष्णामि चौदशि सर्वा सोमो भूत्वा रसात्मकः अहं विश्वनरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधं सर्वस्य चाहं यदि सन्निविष्टो न तस्कुमिल्यानपोहनं च वैदेश सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम् त्वामिमौ पुरुषौ लोके सरक्षाक्षर एव च सरसर्वाणि भूतानि कुचक्षोक्षर उच्यते उत्तमपुरुषस्नन्यं परमात्मने द्युतायत यो लोकत्रयमाविश्य विपल्तव्यय ईश्वर यस्माक्षरमतिर्दोहमक्षरादपि चोत्तमम् अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमं यो मामेव समूलो जानाति पुरुषोत्तमा स सर्वविद् मां सर्वभावेन भारत इति गृह्णान्तं शास्त्रमिदं मुक्तमाया न दध एतद्बुद्धिमानस्य कृतकृतस्य भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगे नाम पञ्चदशोऽध्यायः पुरुषोत्तम योग नामनो 15मो अध्याय समाप्तः।